कदाचन व्रजशिशुभिः समं भवान् वनाशने विहितमते प्रगेतरां समावृतो बहुतरवत्समण्डलैः सते मनैर्निरगमदीशजेमनैः विनिर्यतस्तव चरणाम्बुजद्वयात् उदञ्चितं त्रिभुवनपावनं व्रजः महर्षयः पुलकधरैः कलेबरैः उदूहिरे द्रुतभवदीक्षणोत्सवाः प्रचारयत्यविरलशाद्वले तले पशून् विभो भवति समं कुमारकैः अघासुरोऽन्यरुणदघाय वर्तनीं भयानकसपदिशयानकाकृतिः महाचलप्रतिमतनोर्गुहानिभा प्रसारितप्रथितमुखस्य कानने मुखोदरं विहरणकौत्सुकाद्गताः कुमारकाः किमपि विदूरगे त्वयि प्रमादतः प्रविशति पन्नगोदरं क्व तत्तनौ पशुपकुले सवत्सके विदन्निदं त्वमपि विवेशितः प्रभो सुहृज्जनं विशरणमाशु रक्षितुम् गलोदरे विपुलितवश्मणा त्वया महोरगे लुटति निरुद्धमारुते द्रुतं भवान् विदलितकण्ठमण्डलो विमोचयन् पशून् विनेद्ययौ क्षणं दिवि त्वदुपगमार्तमास्थितां महासुरप्रभवमहो महो महतु विनिर्गते त्वयि तु निलीनमञ्जसा नभस्थलेन नृतुरतो जगुःसुराः सविस्मयैः कमलभवादिभिः सुरैरनुद्रुतस्तदनुगतः कुमारकैः दिने पुनस्तरुणदशामुपेयुषी स्वकैर्भवानतनुत भोजनोत्सवं विषाणिकामपि मुरलीं नितम्बके निवेशयन् कबलधरकराम्बुजे प्रहासयन् कलवचनैः कुमारकान् बुभोदितत्रिदशगणैर्मुदानुतः सुखासनं त्विहतव गोपमण्डले मखासनात् प्रियमिव देवमण्डले इते स्तुतस्त्रिदशवरैर्जगत्पते मरुत्पुरी निलय गदात् प्रपाहि माम् मरुत्पुरी निलय गदात् प्रपाहि माम् गदात् प्रपाहि माम् कदाचन व्रजशिशुभिः समं भवान् वनाशने विहितमते प्रगेतरां समावृतो बहुतरवत्